स्वकीयं व्याख्यानम् अध्यापनं वा आरभे। अद्य श्रीमन्तः जानन्ति कर्तुरीप्सिततमं कर्मिति सूत्रस्य यो हि अर्थः शेखरदिशा अस्माभिः सम्पादितः। इदानीं कर्तुरीप्सिततमं कर्म सूत्रस्थं कर्तृग्रहणम् ईप्सिततमं ग्रहणं तत्रापि तद्घटकीभूतः यः तमप्रत्ययः तस्य प्रयोजनम् एतत् सर्वं यथाक्रमम् अहं प्रतिपादयिष्यामीति मे संकल्पः। ह्यः ईप्सित इत्यत्र यः अक्ता प्रत्ययः अस्ति तदर्थः यः वर्तमानकालः सः विवक्षितो न वा एतस्मिन् विषये विचारः पुरतः उपस्थापितः। अद्य पदकृत्यम् अहं शेखरोक्तदिशा ब्रवीमि। शेखरकारः नागेशभट्टः सिद्धान्तकौमुदीस्थ प्रतीकं गृहीत्वा वदति कर्तुः किम् इति वाक्यं कुतः आगतं? सिद्धान्तकौमुद्यां कारकप्रकरणे। सिद्धान्तकौमुद्यां कर्तुरीप्सिततमं कर्म इति सूत्रस्य व्याख्यावसरे दीक्षितः कर्तुः किम् इत्युक्तं तमेव प्रतीकं गृहीत्वा तमेव उद्धृत्य नागेशभट्टः इदानीं विशदयति, वैशद्येन व्याख्यां करोति, दीक्षितं विशदयति, दीक्षितस्य यत् तात्पर्यं तत् तात्पर्यं विस्फोरयति। तर्हि कर्तुः किम् इत्यस्य दीक्षितोक्तवाक्यस्य तात्पर्यं किमस्ति? तदा इदमेव आगच्छति कर्तुः किम् इत्यस्य इदमेव तात्पर्यं यत् कर्तुरीप्सिततमं कर्म इत्यस्मिन् सूत्रे कर्तृपदं न देयम्। यदि सूत्रे कर्तृपदं न दीयते तदा सूत्रस्य स्वरूपं किं भविष्यति? ईप्सिततमं कर्म इत्याकारकं सूत्रं भविष्यति। कर्तृपदोपादानाभावे कर्तृपदस्य अग्रहिणे कर्तृपदाभावे ईप्सिततमं कर्म इत्येव सूत्रस्वरूपम्। यदि ईप्सिततमं कर्म इत्येव सूत्रस्वरूपं तर्हि आप्तुम् इष्यमाणं यत् कारकं तत् कर्म संज्ञकं स्यात् इति संक्षेपेण सूत्रार्थः। ईप्सिततमम् इत्यस्य अर्थः आप्तुम् इष्यमाणं यत् कारकं तत् कर्म संज्ञकं स्यात्। केन आप्तुम् इति आकांक्षा जागर्ति। यदि आप्तुम् इष्यमाणं कारकं कर्मसंज्ञकम् उच्यते कर्तृपदाभावे तदा इयम् आकांक्षा आगच्छति केन आप्तुम्। यदा कर्तृपदं सूत्रे आसीत् यदा कर्तृपदं दीयते तदा केन आप्तुम् इति जिज्ञासायां प्रत्यासत्तिन्यायेन कर्तृपदार्थ विशेषणीभूत व्यापारेण आप्तुम् अतएव मूले उक्तमासीत् क्रियया आप्तुम् इति कर्तृपदे क्रियया आप्तुम् इति आगच्छति। यदि सूत्रे कर्तृपदमेव नास्ति तदा केन आप्तुम् इति आकांक्षायां व्यापारस्य लाभः कथं भविष्यति, क्रियायाः लाभो कथं भविष्यति इति प्रश्नः वर्तते। यदि क्रियायाः लाभो न भविष्यति तदा आप्तुम् इष्यमाणस्य कर्मसंज्ञा केन आप्तुम् इष्यमाणस्य इति आकांक्षायाः शान्तिः न स्यात्। अतः कर्तृपदं देयं व्यापारलाभाय यदि उच्येत तदा न वक्तव्यं कथं व्यापारलाभः कारकाधिकारात् भविष्यति। केन आप्तुं कारकवृत्तिव्यापारेण कारकपदार्थेऽपि व्यापारः विशेषणीभूतः। यतो हि कारकस्य अधिकारः अस्मिन् सूत्रे। केन आप्तुम् इष्टतमं कारकं कर्मसंज्ञकं स्यात् इति जिज्ञासायां कारकपदार्थ विशेषणीभूतः यः व्यापारः। यतो हि कारकत्वं नाम क्रियाजनकत्वं, क्रिया च साध्यत्वेन अभिधीयमानः कश्चन व्यापारविशेषः। क्रियापदेन साध्यत्वेन प्रतीतिविषयीभूतः व्यापारः क्रियापदेन गृहीतव्यः। सा च क्रिया कारके कुक्षिप्रविष्टा वर्तते। यतो हि कारकं क्रियाजनकं तत्र क्रियाजनके एवं भूते कारके क्रियायाः प्रवेशात् तत्र विशेषणतया प्रविष्टा या क्रिया
तस्याः क्रियायाः केन आप्तुम् इति आकांक्षायां सत्यां व्यापारस्य क्रियायाः लाभो भविष्यति। क्रिया लाभार्थम व्यापार लाभार्थम यत् सूत्रे कर्तृग्रहणं कृतं वर्तते तच्च कर्तृग्रहणं न कार्यम् इति दीक्षितोक्तस्य आशयः इति नागेशभट्टः प्रथमं दीक्षितस्य आशयं प्रतिपादयति। अतएव शेखरे कथयति। इदानीं शेखर ग्रन्थम् अहं पठामि। नागेशभट्टः कथयति कर्तुः किम्, अग्रे कथयति तदभावेपि। तदभावेपि इत्यस्य अभावेपि यदि सूत्रे कर्तृग्रहणं नास्ति तदपि तदभावेपि केन आप्तुम् इति आकांक्षायां, यतोहि आप्तुम् इष्टतमं कारकं कर्मसंज्ञकम् इति सूत्रार्थः सम्पद्यते चेत् तदा अवश्यं करणाकांक्षा भवति। केन आप्तुं तस्याः करणाकांक्षायाः संपूर्तिः कर्तृपदात् भवति स्म। इदानीं कर्तृपदं नास्ति, कर्तृपदार्थः न तत्र प्रविष्टः, अतः करणाकांक्षायाः शान्तिः कथं भविष्यति। तदा नागेशभट्टः कथयति केन आप्तुम् इति आकांक्षायां कारकाधिकारात् व्यापार लाभः। कारकाधिकारेण क्रियायाः लाभो भविष्यति। एतावता किम् आगच्छति, कर्तृपदं क्रियालाभाय वर्तते। अतएव यदि क्रियालाभः अन्येन केनचित् उपायेन स्यात् तदैव कर्तृग्रहणं व्यर्थं स्यादिति। यदि कर्तृग्रहणस्य यत् प्रयोजनं तत् प्रयोजनम् अन्यथा सिद्धं नो चेत् तदा कर्तृग्रहणस्य वैयर्थ्यं प्रतिपादयितुं न केनापि शक्यते। अतः कर्तृपदस्य प्रयोजनं व्यापार लाभः। व्यापार लाभस्तु कारकाधिकारात् भविष्यति। यथा कर्तृपदार्थे व्यापारः विशेषणीभूतः तथैव कारक पदार्थेपि व्यापारः विशेषणीभूतः। अतः प्रत्यासत्ति न्यायेन उपस्थितत्वात् यथा कर्तृपदार्थः उपस्थितः आसीत् तथैव कारक पदार्थोपि उपस्थितः कर्तृग्रहणाभावेपि। अतः प्रत्यासत्ति न्यायेनैव कारक पदार्थे विशेषणीभूता या क्रिया यश्च व्यापारः तस्य व्यापारस्य लाभो भविष्यति। केन आप्तुम् इति आकांक्षया लाभो भविष्यति। तर्हि क्रियायाः लाभो जातः किमर्थं कर्तृग्रहणम् इति प्रश्नः। इति कर्तुः किम् इति प्रश्नस्य आशयः मूलोक्तवाक्यस्य सिद्धान्तकौमुदीस्थस्य। इदानीम् उत्तरं किमस्ति एतस्य कर्तुः किम् इत्यस्य। तदा उत्तरं स्वयमेव दीक्षितः इदानीम् उत्तरं ददाति यत् मासेषु अश्वं बध्नाति। मासेषु अश्वं बध्नाति इत्यत्र मासानां कर्मत्वं न स्यात्, अतएव कर्तृपदं देयम्। प्रथमं कर्तृपदस्य प्रयोजनं किं, व्यापारलाभः। सच व्यापारलाभः कारकाधिकारात् भविष्यति। यदि कारकाधिकारात् भविष्यति तदा कारकवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यं यत् तत् कारकं कर्मसंज्ञकम् इति सूत्रार्थः। कारकवृत्ति व्यापार यथा कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यं यत् कारकं तत् कर्म तथैव कारकवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यं यत् कारकं तत् कर्म एतावान् अर्थः निष्पद्यते। कर्तृग्रहणाभावे व्यापार लाभः जातः, किंतु मासेषु अश्वं बध्नाति इत्यत्र सत्यपि व्यापार लाभे कुत्र दोषः, कथं दोषः। सत्यपि व्यापार लाभे व्यापारः अस्माभिः अधिगतः। कारकवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देशता यस्य तस्य कर्मसंज्ञा भवति इति सत्यं, किंतु व्यापार लाभे सत्यपि मासेषु अश्वं बध्नाति इत्यत्र कथं दोषः। यद् उत्तरं दीक्षितेन दत्तं तदा इदानीं विचार्यम्। संक्षेपेण शेखरे लिखितं वै शब्देन अहम् उपस्थापयामि। दीक्षितः यत् उत्तरं ददाति कर्तृपदाभावे व्यापार लाभेपि कारकाधिकारात् मासेषु अश्वं बध्नाति इत्यत्र दोषः कथं, कुत्र दोषः। तदा मासानां कर्मत्वं यथा न स्यात् तदर्थं कर्तृपदं देयम्। सत्यपि व्यापार लाभे कारकवृत्ति व्यापार विशिष्ट फलाश्रयत्व कथनेपि तर्हि दोषः मासानाम् इत्यत्र। तर्हि कर्तृपदाभावे कारकद्वारा व्यापार लाभे कारकवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्य इत्याकारक अर्थकरणे मासानाम् इत्यस्य कर्मसंज्ञा कथं भविष्यति इति समन्वयः कर्तव्यः। तदा क्रियते मासानाम् इति कारकवृत्तिः व्यापारः। यथा मासेषु अश्वं बध्नाति चैत्रः, यथा चैत्रः कारकं तथैव अश्वः अपि कारकं। यतोहि कारकवृत्ति व्यापारः अङ्गीक्रियते। अत्र चैत्रः मासेषु अश्वं बध्नाति इत्यत्र अश्वः अपि कारकं कर्म कारकं वर्तते। तर्हि अश्वभूतं यत् कारकं तत् कारकवृत्तिः यः व्यापारः, तर्हि अश्ववृत्तिः यः व्यापारः गलबिलाद संयोगानुकूल व्यापारः। तादृश व्यापार प्रयोज्यं फलं
व्यापारे विशिष्टम फलम भक्षणम गलबिलाद संयोगः संयोगवान संयोगाश्रयः मासः अतः इच्छोद्देश्यस्य अयं मासः कारकवृत्तिः कारकं तावदस्वः तदवृत्ति व्यापारः गलबिलाद संयोगानुकूल व्यापारः व्यापार विशिष्टम फलम गलबिलाद संयोगः फलाश्रयत्वेन इच्छा अयं मासः मदवृत्ति व्यापारजन्य फलाश्रयो भवतु तादृश फलाश्रयत्व प्रकारिका इच्छा निरूपितोद्देश्यं वर्तते मासिति अतः मासस्य कर्म संज्ञा पुनरपि प्राप्ता व्यापार लाभेपि कर्तृपदाभावे केन आप्तुमिति आकांक्षया कारकवृत्ति व्यापार लाभे मासेषु अश्वं बध्नाति इत्यत्र मासस्य कर्म संज्ञा प्राप्ता यतो हि यथा कारकम चैत्रः तथा कारकम अश्वः यदि अश्ववृत्ति व्यापारः अंगीक्रियते तदा सच व्यापारः गलबिलाद संयोग जनक व्यापारः तादृश व्यापार विशिष्टं फलं गलबिलाद संयोगः तादृश व्यापार विशिष्ट फलाश्रयत्वेन इच्छा वर्तते अश्वस्य अयं मासः मदवृत्ति व्यापारजन्य फलवान् भवतु तदिच्छोद्देश्यं किं मासः वर्तते अतः मासानां कर्मत्वम् इदानीं प्राप्तं तस्य कर्म संज्ञा न स्यात् तदर्थं कर्तृपदं देयं सत्यपि व्यापार लाभे इति दीक्षितस्य आशयः किन्तु इदानीम् इदमपि विचार्यम् यत् मासेषु अश्वं बध्नाति इत्याकारकं वाक्यं दीक्षितेन दत्तं तदा एतस्य वाक्यस्य तात्पर्यं कीदृशमासीत् किम अभिप्रायं गृहीत्वा दीक्षितः इदं प्रत्युदाहरणं ददाति अत्र अभिप्रायद्वयं प्रतीतं भवति एकः अभिप्रायः कश्चित् बध्नातेः कर्ता एवं इच्छति यत् अयम् अश्वः मासम अस्नीयात् जेन पुष्टः स्यात् इति एकः अभिप्रायः पुष्ट्यर्थम् अयम् अश्वः मास भक्षणेन पुष्टो भवेत् इति तात्पर्येण यदि मासेषु अश्वं बध्नाति इति अभिप्रायेण उदाहरणम् अथवा मासेषु प्रसक्तम् अश्वं मास नाशो मा भूत् तस्मात् इति अभिप्रायेण वा उदाहरणम् अभिप्रायद्वयम् एतस्य वाक्यस्य प्रतीतं तावद्भवति अभिप्रायद्वयं तात्पर्यद्वयं मया एकं तात्पर्यम् उपस्थापितं प्रथमं तात्पर्यं यदि इदमस्ति यत् कश्चित् बध्नातेः कर्ता बन्धनक्रियायाः कश्चित् कर्ता एवम् अभिप्रैति यत् अयं मदीयः अश्वः मासभक्षणेन पुष्टो भवेत् तदर्थं मासेषु अश्वं बध्नाति इति एकं तात्पर्यं किञ्च मासनाशः न स्यात् अयम् अश्वः मासेषु प्रसक्तः तर्हि तस्मात् अयं मासः नष्टो मा भवेत् तदर्थम् अन्यत्र बध्नाति इति अभिप्रायेण वा उदाहरणं प्रत्युदाहरणम् इति अभिप्रायद्वयं तात्पर्यद्वयम् एकं तात्पर्यं सिद्धान्तकौमुद्याम् आगतं द्वितीयं तात्पर्यं नैव आगतं भवन्तः शृण्वन्तु एकमेव तात्पर्यं विस्फोरयति दीक्षितः सः कथयति कर्मणा ईप्सिताः मासा न तु कर्तुः कर्मणा ईप्सित मासेषु प्रसक्तम् अश्वम् अन्यत्र बध्नाति इति अभिप्रायेण अतेवाः कर्मणः ईप्सिता मासा न तु कर्तुः तर्हि कर्मणः कर्म किं वर्तते अश्वः इच्छति अभिप्रैति किन्तु बध्नातेः कर्ता नाभिप्रैति यतो हि मासनाशो मा भूत् अतः अन्यत्र बध्नाति दीक्षितस्तावत् एकमेव तात्पर्यं मनसि गृहीत्वा प्रत्युदाहरणं ददाति द्वितीयं तात्पर्यं दीक्षितेन सिद्धान्तकौमुद्यां नैव उरवीकृतम् किन्तु नागेशभट्टः तात्पर्यद्वयं मनसि कृत्य इदानीं मासेषु अश्वं बध्नाति इति वाक्यविषये विचारयितुम् इच्छति तर्हि प्रथमं तावत् दीक्षितस्य यत् तात्पर्यं वर्तते सिद्धान्तकौमुद्यां तत् तात्पर्यं मनसि कृत्य इदानीं विस्फोरयति सः कथयति यदि इदमेव तात्पर्यं यत् मासेषु प्रसक्तः अश्वः तस्मात् मासनाशो मा भूत् अतः अन्यत्र बध्नाति इति अभिप्रायेण यदा उदाहरणं ददाति तदा ईप्सितः मासः केवलं कर्मणः ईप्सिताः मासाः वर्तन्ते न तु कर्तुः कर्म पदार्थः यः अश्वः सः इच्छति मासभक्षणं किन्तु बध्नाते यः कर्ता देवदत्तादिः चैत्रः सः नेच्छति अतएव यदि कर्तृपदं दीयते कथयति कर्मणा ईप्सिता यदि कर्तृपदं दीयते तदा कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यस्य कर्म संज्ञा भविष्यति यदि कर्तृपदं दीयते
तदा मासस्य कर्म संज्ञा न भविष्यति आदौ दीक्षितस्य इदं तात्पर्यम्। प्रथमं यत् तात्पर्यं दीक्षित कथयति यदि कर्तृपदं दीयते न दीयते तदा कारकपदेन मया उक्तम अस्वः गृहीतव्यः कारकवृत्तिव्यापारः तर्हि अस्ववृत्तिव्यापारः गलविलाद संयोगानुकूल व्यापारः। अतएव कर्तृपदं देयं। यदि कर्तृपदं दीयते तदा कर्तृवृत्तिव्यापार प्रयोज्य फलाश्रयत्वेन इच्छोद्देश्यस्य कर्म संज्ञा कर्तव्या। कर्तृवृत्तिव्यापारः न तु कारकवृत्तिः। तर्हि कर्तृवृत्ति अर्थात कर्तु ईप्सिता ये सन्ति आप्तुम इष्टतमाः ये सन्ति तेषां कर्म संज्ञा भविष्यति। यदि कर्तृपदं दीयते कर्तु ही इच्छा गृहीतव्या। कीदृशी इच्छा? व्यापार विशिष्ट फलाश्रयत्वेन इच्छा। कर्तु ही अत्र कर्ता कः वर्तते? बध्नाते कर्ता चैत्रः। तस्य इच्छा कीदृशी वर्तते? यद् अयं नाशः मासस्य नाशः न स्यात् तस्मात् इच्छा कीदृशी वर्तते? रज्जु शंकु संयोगानुकूल व्यापारः। कर्ता यदि चैत्रः यदि कर्तृपदं दीयते तदा कर्ता चैत्रः तद्वृत्ति व्यापारः वर्तते रज्जु शंकु संयोगानुकूल व्यापारः। तादृश व्यापार विशिष्ट फलाश्रयत्वेन तस्य इच्छा अयं रज्जु शंकु मदवृत्ति व्यापार जन्य रज्जु शंकु संयोगवान भवतु। तर्हि रज्जु शंकु संयोगवान मासः न भविष्यति रज्जु शंकु संयोगवान अश्वः भविष्यति। तर्हि अश्व एव ईप्सितः अतः अश्वस्यैव कर्म संज्ञा भविष्यति न तु मासस्य। अतः कर्तृपदं देयम् इति दीक्षितस्य अभिप्रायः। मन्येऽहं सर्वैरपि अवगतं यदि कर्तृपदं न दीयते तदा कारकवृत्तिः व्यापार प्रयोज्य फलाश्रयत्वेन इच्छोद्देश्यस्य कर्म संज्ञा भविष्यति। कारकपदेन यथा चैत्रः तथा अश्वः अपि अश्ववृत्ति व्यापारः गलविलाद संयोगानुकूल व्यापारः व्यापार विशिष्टं फलं गलविलाद संयोगः। तादृश व्यापार विशिष्ट फलाश्रयत्वेन इच्छा कारकस्य किं वर्तते? अयं मासः मदवृत्ति व्यापार जन्य फलवान भवतु अतः फलाश्रयत्वेन इच्छोद्देश्यस्य मासस्य कर्म संज्ञा भविष्यति। सा च कर्म संज्ञा न स्यात् तदर्थं दीक्षितेन उक्तं कर्तृपदं देयम्। कर्तृपदे दाने न कारकवृत्ति व्यापारः ग्राह्यः अपितु कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यता ग्राह्या। यदि कर्तृवृत्ति इच्छा ग्राह्या व्यापार विशिष्ट फलाश्रयत्वेन तदा कर्ता अश्वः न वर्तते मासे स्वस्वं बध्नाति कर्ता तु चैत्रः। यदि चैत्रः तर्हि चैत्रवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन चैत्रस्य इच्छा कीदृशी? इयमेव इच्छा यद् अयम् अश्वः मदवृत्ति व्यापार जन्य फलवान् तद्वृत्ति व्यापारः रज्जु शंकु संयोगानुकूल व्यापारः रज्जु शंकु संयोगानुकूल व्यापार जन्यं फलं रज्जु शंकु संयोगः रज्जु शंकु संयोगवान् अश्वः न तु मासः अतः मासस्य कर्म संज्ञा न भविष्यति अश्वस्यैव इत्यभिप्रायेण दीक्षितेन कर्तृपदस्य प्रयोजनम् उपात्तम्। तमेव अंगीकृत्य तमेव स्वीकृत्य इदानीं नागेशभट्टः शेखरे वदति मासेषु इति प्रतीकम् आदाय कथयति मासेषु इति मासेषु प्रसक्तमस्वम् अन्य मासनासो मा भूत् अन्यत्र बध्नाति इत्यर्थः दीक्षितस्य दीक्षितोक्तस्य अभिप्रायस्य इदमेव तावत् तत्त्वम्। एवञ्च तद आह अतएव दीक्षितः शेखरे मूले आह किं कर्मणः ईप्सिताः मासा न तु कर्तुः। यदा कर्तृपदं दीयते तदा कर्तुः ईप्सितः मासः न वर्तते कर्म संज्ञकः यः अश्वः तद् ईप्सितः मासः। अर्थात कर्मवृत्ति व्यापारः कर्म कारकवृत्ति व्यापारः न ग्राह्यः कर्तृपददाने कर्तृवृत्ति व्यापारः ग्राह्यः। कर्तृवृत्ति व्यापारः गलविलाद संयोगानुकूल व्यापारः नास्ति रज्जु शंकु संयोगानुकूल व्यापारः। रज्जु शंकु संयोगानुकूल व्यापार जन्यं फलं रज्जु शंकु संयोगः। तादृश रज्जु शंकु संयोगवान् भवतु कः? अश्वेव न तु मासः अतः मासस्य कर्म संज्ञायाः व्यावृत्तिः सिद्धा कर्तृपदे दाने इति दीक्षितस्य तात्पर्यम् इदानीं नागेशेन विस्फोरितम्। किन्तु इदानीं भवन्तः विभावयन्तु विचिन्तयन्तु यत् कर्तृपदे दानेपि दोषः दीक्षितोक्ते प्रथमे तात्पर्ये कर्तृपद दानेपि दोषः। इदानीम् अग्रिमं यद् वदामि तद् मूलोक्त भिन्नं मूले एतादृशं नागतं तथापि यत् उत्तरोत्तर ग्रंथेषु टीका ग्रंथेषु कर्तृपदस्य यत् प्रयोजनं दीक्षितेन प्रथमाभिप्रायेण दत्तं तत्रापि दोषः इति सर्वं मनसि कृत्य टीका ग्रंथेषु लिखितं किं वर्तते गुरुचरणैः किमुक्तम् एतत् सर्वं यः अनुभवः अस्माभिः अधिगतः तम् अनुभवम् इदानीं वितरामि। कर्तृपद प्रदानेपि दोषः यदि कर्तुरीप्सितमं कर्म इत्यत्र कर्तृपदं दीयते एवं उच्यते कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन तदा यथा बध्नाते कर्ता चैत्रः तदा भक्षयते कर्ता अश्वः। किं कर्तृपद प्रदानेन अश्वस्य ग्रहणं न भविष्यति?
चैत्रस्यैव ग्रहणं चैत्रेव कर्ता अश्वः कर्ता नास्ति अश्वोऽपि कर्ता कस्य भक्षणस्य तर्हि भक्षयते कर्ता अश्वः बध्नाते कर्ता चैत्रः कस्य कस्य धातोः कस्य धात्वर्थस्य कर्ता गृहीतव्या इति सूत्रे नास्ति सूत्रे तो केवलं सामान्यं कर्तृपदम् उपात्तम् अयं कर्ता एतद् धातु वृत्ति व्यापारस्य व्यापाराश्रय एतद् धात्वर्थ निरूपितः एव ग्राह्य एतद् व्यापाराश्रय एतद् धातुवाच्य व्यापाराश्रयः एव कर्तृपदेन ग्राह्य इति कश्चन उल्लेखः कश्चन प्रतिबन्धः कश्चन अनुबन्धः कर्तृपद प्रदानेपि नास्ति। अतः यदि कर्तृपद दानेपि कश्चन अनुबन्धः नैव आगतः कर्तृपदेन यस्य कस्यापि धात्वर्थस्य यस्याः कस्यापि क्रियायाः कर्ता गृहीतव्या यदि भवद्भिः कर्तृपदं दत्तं मासेषु वस्वं बध्नाति इत्यत्र पुनरपि दोषः यतो हि कर्तृपदं दत्तं कर्तृपद दानेपि अत्र कर्ता कस्याः क्रियायाः कर्ता इति उल्लेखः श्रीमद्भिः न कृतः यथा भवद्भिः बंधन क्रियायाः कर्ता चैत्रः भवद्भिरङ्गीकृतः तथैव भक्षण क्रियायाः कर्ता अश्वः अस्माभिरङ्गीक्रियते। अतः यदि भक्षण क्रियायाः कर्ता अश्वाङ्गीक्रियते तदा कर्तृपदेन अस्माभिः अश्वः गृहीतः स च अश्वः कस्याः क्रियायाः कर्ता भक्षण क्रियायाः कर्ता तद्वृत्ति व्यापारः रज्जु गलविलाद संयोगानुकूल व्यापार विशिष्टं फलं गलविलाद संयोगः फलाश्रयत्वेन इच्छा अयं मासः मदवृत्ति व्यापारजन्य फलवान् भवतु अतः फलाश्रयत्वेन इच्छोद्देश्यं मासः अतः मासस्य कर्मत्वापत्ति पुनरपि तदवस्था भक्षितेऽपि लसुने न शान्तो व्याधि कर्तृपदम् उपात्तं तदपि दोषः इदानीं दुरुद्धरः कर्तृपद प्रदानेऽपि दोषस्य दुरुद्धरत्वं दोषः दुरुद्धरः दोषम् इदानीं वारयितुं न शक्यते कर्तृपद प्रदानेऽपि यतो हि कस्याः क्रियायाः कर्ता गृहीतव्यः इति भवद्भिः उल्लेखः न कृतः केवलं सामान्येन उक्तं कर्तृवृत्तिव्यापारः गृहीतव्यः मासेषु अश्वं बध्नाति इत्यत्र अश्वोऽपि कर्ता चैत्रोऽपि कर्ता चैत्रः बध्नाते कर्ता अश्वः भक्षयते कर्ता यदि अश्वः भक्षयते कर्ता तदा अश्ववृत्तिव्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यस्य मासस्य कर्म संज्ञा पुनरपि प्राप्ता कर्तृपद प्रदानेऽपि अतः भक्षितेऽपि लसुने न शान्तो व्याधिः इति रीत्या कर्तृपदस्य वैयर्थ्यं तादवस्थम् इति शंका इदानीम् आगच्छति। एतावान् विचारः वैयाकरण संप्रदाय परंपरायां बारंबारम् आगच्छति। कर्तृपद प्रदानेऽपि अयं दोषः एतद् दोषवारणाय किं करणीयं कर्तृपदम इदानीं पुनरपि व्यर्थम यदि कर्तृपदम पुनरपि व्यर्थम तदा किं करणीयं तदा वक्तव्यं कर्तृपद प्रदान कर्तृग्रहण सामर्थ्यात् अत्र कर्तृपदम व्यर्थम यदि व्यर्थम तदा तत्सामर्थ्यात् किमपि करणीयं कश्चन अनुबन्धः प्रदेयः यदि एतस्याः क्रियायाः कर्तृत्वं ग्राह्यं नान्यस्याः एतावान् प्रतिबन्धः अत्र कर्तव्यः तर्हि कर्तृग्रहण सामर्थ्यात् एतावान् अनुबन्धः अस्माभिः क्रियते। कः अनुबन्धः कर्तृग्रहण सामर्थ्यात् एतावान् अनुबन्धः यद्धातु वाच्य फलाश्रयत्वेन इष्टस्य यस्य कर्म संज्ञा चिकीर्षिता तद्धातु वाच्य व्यापाराश्रयस्यैव कर्तृत्वं ग्राह्यम्। कर्तृग्रहणं व्यर्थम सत् कथयति किं कथयति यद्धातुवाच्य फलाश्रयत्वेन इष्टस्य कर्म संज्ञा चिकीर्षिता तद्धात्वर्थ निरूपितमेव कर्तृत्वग्राह्यम्। यद्धातुवाच्य यदि बंध धातुवाच्य फलाश्रयत्वेन इष्टस्य स्वस्य कर्म संज्ञा तदा बंध धात्वर्थ निरूपितः एव कर्ता गृहीतव्यः। यदि चैत्रः अश्वं मासेषु अश्वं बध्नाति इत्यत्र यदि बंध धात्वर्थ निरूपित बंध धातुवाच्य फलाश्रयत्वेन इष्टस्य अत्र कर्म संज्ञा यदि चिकीर्षिता तदा तद्धातुवाच्य या वाच्यः यः व्यापारः तन्निरूपितमेव कर्तृत्वं ग्राह्यम् इति कर्तृपदं व्यर्थं सत् ज्ञापयति। व्यर्थं सत् किं ज्ञापयति यत् अत्र स्ववाचक धातुवाच्यम् एव फलं ग्राह्यम् इत्यस्य तात्पर्यम्। स्ववाचक एव फलं ग्राह्यम् स्ववाचक धातुवाच्यत्वम्। अतः कर्तृपदम व्यर्थम सत्तत् सामर्थ्यात् प्रकृत धातुपात प्रधानीभूत व्यापाराश्रयः एव कर्तात्र गृहीत। प्रकृत धातुपात्य मासेषु अश्वं बध्नाति इति वाक्ये प्रकृत धातुपातः बंध धातु न तो भक्ष धातु अतः भक्षयतेर् ग्रहणं न भविष्यति।
वाक्ये तस्य उपात्तत्वाभावात्। अतः यदि बंध धातु गृह्यते प्रकृत कर्तृपदेन किं ग्राह्यम प्रकृत धातु उपात्त प्रधानीभूत व्यापार प्रकृत धातु पदेन किं ग्राह्यम बंध धातु क्यों भक्ष धातु प्रकृते मासे स्वस्वं बध्नाति इत्यत्र बंध भक्ष धातु उपादान नासति। अतः प्रकृत धातु उपात्तः एव कर्ता गृहीतव्या। कर्तृग्रहणं व्यर्थम सद ज्ञापयति प्रकृत धातु उपात्तः कर्ता गृहीतव्य। प्रकृत धातु पदेन बंध धातु यतो हि बंधेव तत्र वाक्ये उपात्तः वर्तते न तु भक्ष धातु। अतः कर्तृग्रहणं व्यर्थम सद ज्ञापयति प्रकृत धातु उपात्तः कर्ता गृहीतव्य। तर्हि प्रकृत धातु बंध धातु तद्धातु उपात्तः कर्ता चैत्रेव न तु अस्य। अतः चैत्रवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यस्य यदि कर्म संज्ञा बंध धातु चैत्रवृत्ति व्यापारः रज्जु शंकु संयोगानुकूल व्यापारः तादृश व्यापार विशिष्टं फलं रज्जु शंकु संयोगः कथम स्ववाचक धातु वाच्यत्वेन स्वप्रयोज्यत्वेन। अतः उभय संबंधेन रज्जु शंकु संयोगः व्यापारवाचक धातुवाच्यः व्यापारः रज्जु शंकु संयोगानुकूल व्यापार व्यापार स्ववाचक व्यापारवाचको धातु बंध धातु तद वाच्यम फलम भक्षण नासति गलबिलादि संयोगः नासति अपितु तद वाच्यम फलम रज्जु शंकु संयोगः। तादृश रज्जु शंकु संयोगाश्रयस्य कर्म संज्ञा केवलम अस्वस्य भविष्यति मासस्य न भविष्यति। अतः स्ववाचक धातु वाच्यत्वं स्वप्रयोज्यत्वं तर्हि स्ववाचक धातु वाच्यत्व कर्तृग्रहण सामर्थ्यात् आगच्छति। भक्षणं स्ववाचक धातु वाच्यं नास्ति। यद्यपि भक्षणम् अस्ति तथापि तद्भक्षणं यद्भक्षणस्य कर्ता स्वः तद्भक्षणम् इदानीं तत्र प्रकृत धातु उपात्तः नास्ति। भक्षणं च यद्भक्षणं फलं तच्च भक्षणं स्ववाचक धातु वाच्यं नास्ति। बंध धातु वाचकः यः बंध धातु वाचक व्यापार वाचकः यः बंध धातुः तद् वाच्यं फलं भक्षणं नास्ति। अतः स्ववाचक धातु वाच्यत्वं भक्षणे न गच्छति। अतः भक्षणाश्रयस्य आश्वस्य कर्म संज्ञा नयु भविष्यति इति एकम तात्पर्यमासीत्। किं तात्पर्यं मासेषु प्रसक्ता स्वाहा मासनासो माभूत अन्यत्र बध्नाति तदाह कर्मणः ईप्सिता मासा न तु कर्तुः यद अभिप्रायं दत्तवान् दीक्षितः तादृशम् अभिप्रायं गृहीत्वा नागेश भट्टेन अत्र अस्य ग्रन्थस्य व्याख्या कृता। कर्तृग्रहणं व्यर्थं सद् ज्ञापयति प्रकृत धातु उपात्तः कर्ता गृहीतव्यः। तस्य इदं तात्पर्यं स्ववाचक धातु वाच्यमेव फलं ग्राह्यम्। भक्षणं स्ववाचक धातु वाच्यं फलं नास्ति। व्यापारवाचक बंध धातु वाच्यं फलं नास्ति। अतः व्यापारवाचक बंध धातु वाच्यं फलं भक्षणं नास्ति। अतः भक्षणाश्रयत्वेन अश्वस्य कर्तृत्वेन भक्षण क्रिया निरूपितत्वेन अश्वस्य ग्रहणं कर्तृत्वेन ग्रहणं न भविष्यति। तस्मात् कर्तृग्रहणे न काचित् क्षतिः इत्युत्तरं दत्तम्। किन्तु यदा अग्रे विचारः क्रियते तदा पुनरपि आगमिष्यति। अत्र दोषः है। द्वितीयः यह अभिप्राय प्रथमाभिप्रायेण कर्तृग्रहणस्य सार्थक्यं प्रतिपादितम्। अभिप्रायः पुष्ट्यर्थं मासक्षेत्रे यदि अस्वं बध्नाति कश्चित् पुष्ट्यर्थं यदि बध्नाति तदा भक्षणं बन्धनव्यापार प्रयोज्यं तदा तस्य वारणं स्वप्रयोज्यत्व निवेशे न भवति। अतएव स्ववाचक धातु वाच्यत्वं कर्तृग्रहण बलात् अंगीकर्तव्यः। पुनः हम कथयामि शृण्वन्तु। द्वितीय अभिप्रायः का ग्रन्थस्य यदि कश्चित् वदनातेः कर्ता एवं अभिप्रायेण मासक्षेत्रे अस्वं बध्नाति यत् अयम् अश्वः मासभक्षणो पुष्टो भवतु अयम् अश्वः मासभक्षणद्वारा इति अभिप्रायेण यदा कश्चित् बध्नाति मासक्षेत्रे अस्वं तदा स्ववाचक धातु वाच्यत्वं यदि न निवेश्यते कर्तृग्रहणं न निवेश्यते तत्सामर्थ्यात् स्ववाचक धातु वाच्यत्वं न अंगीक्रियते। वैशिष्ट्य नियामके संबंधे मया पूर्वमुक्तं। यदि एवं न दीयते केवलं स्वप्रयोज्यत्वं दीयते तदा मासेषु अस्वं बध्नाति इत्यत्र कर्तृग्रहण प्रदानेपि कर्तृग्रहणदानेपि दोषः तदवस्था। कथं कर्तृवृत्ति व्यापार प्रयोज्यं फलं यथा रज्जु शंकु संयोगः तदा भक्षणमपि। कथं पुष्ट्यर्थं यदा मासक्षेत्रे अस्वं बध्नाति तदा बंधन व्यापार प्रयोज्यं वर्तते भक्षणं। यदि भक्षणं वर्तते तदा भक्षणाश्रयस्यापि अश्वस्य पुनरपि कर्तृत्वं कर्मत्वं तच्च न स्यात्। तदा किं देयं तदा कर्तृपदं देयं स्ववाचक धातु वाच्यत्वं निवेश्यम्। एतावता व्यापारवाचकः बंध धातुः तद् वाच्यं भक्षणं नास्ति। यद्यपि भक्षणं
बंधन व्यापार प्रयोज्यम पुष्ट्यर्थम यदा बधनाति तदा प्रयोज्यम किंतु बंधन व्यापार वाचक बंध धातु वाच्यम भक्षण नास्ति अतएव कर्तृग्रहणं दीयते। यदि कर्तृग्रहणं न दीयते केवलं स्वप्रयोज्यत्वमेव निवेश्यते स्ववाचक धातु वाच्यत्व न निवेश्यते यतो हि अयं संसर्गः फले व्यापारस्य वैशिष्ट्य नियामकः यः संसर्गः स्ववाचक धातु वाच्यत्व रूपः आगतः सः संसर्गः कर्तृग्रहण महिम्ना आगतः। यदि कर्तृग्रहणं नास्ति व्यर्थम तदा अयं संसर्गः नागमिष्यति केवलं स्वप्रयोज्यत्वम् आगमिष्यति तदा मासेषु अस्वं बध्नाति इत्यत्र दोषस्य तादवस्थ्यं यतो हि भक्षणं पुष्ट्यर्थं यदा मासक्षेत्रे अस्वं बध्नाति देवदत्तः तदा देवदत्तवृत्तिव्यापारः या बन्धनरूपव्यापारः तादृशव्यापारप्रयोज्यं यथा रज्जुशङ्कुसंयोगः तदा गलविलादसंयोगोऽपि अतः गलविलादसंयोगाश्रयस्य मासस्य पुनरपि कर्मत्वापत्तिः सा च आपत्तिः न भवेत्। तदर्थं किं देयं कर्तृपदं देयं कर्तृग्रहणबलात् वाचक धातु वाच्यत्वं निवेश्यम अतः भक्षणम इदानीं बंधन व्यापार प्रयोज्यम किंतु बंधन व्यापार वाचक यह बंध धातु तद वाच्यम नासति अतः भक्षणाश्रयस्य मासस्य कर्म संज्ञा न भवति इति द्वितीयाभिप्रायः। एतत् सर्वं मनसि कृत्य ग्रंथ कृता सर्वं व्याख्यातं कर्तृपदस्य प्रयोजनं व्याख्यातम्। इदानीं नागेशभट्टः कथयति अग्रे तमपग्रहणं किम् इति मूले आगतमासीत्। भवद्भिः द्रष्टव्यं परम सिद्धांत कौमुद्याम कारक प्रकरणे कर्तुरीप्सितमं कर्म सूत्र विचार प्रसंगे कर्तुः किं मासेष्वस्वं बध्नाति तमप किं पैसा ओदनं भुंक्ते इति वाक्यं मूले आगतमासीत्। तर्हि तमप किम् इत्यस्य प्रयोजनं पैसा ओदनं भुंक्ते नास्ति। तमप ग्रहणं किम् इत्यस्य प्रयोजनम् अग्नेः माणवकं वारयति वर्तते। कथं तमप किम् एतस्य प्रयोजनं पैसा ओदनं भुंक्ते। कृतभोजनोऽपि देवदत्तः पयः लाभेन पुनः ओदन भोजने प्रवर्तते इति अभिप्रायेण पैसा ओदनं भुंक्ते इत्यत्र पैसः कर्मत्वापत्तिः तमपग्रहणाभावे यद् दीक्षितेन उक्तं मूले तस्य इदं तात्पर्यं नास्ति। तमपग्रहणम् इत्यस्य किं तात्पर्यं नागेशः तदीयं तात्पर्यं विस्फोरयति यद् अवयवद्वारा समुदाये प्रश्नः अवयवद्वारा दीक्षितः समुदाये प्रश्नं कर्तुम् इच्छति न तमपद्वारा। तमपग्रहणं किं तमपघटितग्रहणं किमर्थः इति। तमपग्रहणं यत्र तद्ग्रहणं किमर्थः तत्र तमपग्रहणम् इत्यत्र बहुव्रीहि समासः। तमपग्रहणं किम् इत्यस्य अर्थः तमपग्रहणं यत्र तत् किं तो तमपग्रहणं कुत्र वर्तते ईप्सितम् इति समुदाये। तर्हि तमपग्रहणं किम् इत्यत्र तमपग्रहणम् इत्यत्र बहुव्रीहिणा तमपग्रहणं यत्र इति बहुव्रीहिणा ईप्सितमम् इत्याकारकं पदं लब्धं भवति। अतः ईप्सितमम् इत्याकारकं पदं किम् इति दीक्षितोक्तस्य ग्रन्थस्य तात्पर्यम्। यदि ईप्सितमं पदं न दीयते कर्तुः कर्म दीयते तदा किं भविष्यति। तदा नागेशः कथयति कर्तुः कम इति कथनेन संगीनः लाभो न भविष्यति। कर्तुः कर्म तर्हि कर्तुः कस्य कर्म संज्ञा एतत् सर्वं जिज्ञास्यं भविष्यति। अतः नागेशः कथयति तमपग्रहणं यत्र इति बहुव्रीहिणा ईप्सितम् इति पदाभावे तस्य स्थाने उद्देश्यम् इति पदं देयं कर्तुरुद्देश्यं कर्म इत्याकारकं सूत्रं कर्तव्यं। किमर्थम् ईप्सितमम् इत्याकारकं पदं दीयते। आहोषित ईप्सिततमम् इत्याकारकं यत्पदं तत्पद घटितं सूत्रं किमर्थम् उद्देश्यम् इत्याकारकं यत्पदं तत्पद घटितं सूत्रं कार्यम्। एतावता कर्तुरुद्देश्यं कर्म इदं सूत्रं कार्यं कर्तुरीप्सितमं कर्म इदं सूत्रं न कार्यम् इति तमपग्रहणं किम् इति वाक्यस्य अभिप्रायः। मया उक्तमेव बहुव्रीहिणा तमपग्रहणं यत्र यस्मिन् पदे तादृशं पदं किमर्थम् इति प्रश्नकारस्य इति दीक्षितस्य प्रष्टुः आशयः। तदा अतएव नागेशभट्टः लघुशब्देन्दुशेखरस्य मौलिके चिन्तने मूले लिखति किम् अवयवद्वारा समुदायस्य प्रश्नः। यदि अवयवद्वारा समुदायस्य प्रश्नः तदा कर्तृद्देश्यं कर्म इत्येव अस्तु इति अभिप्रायः इति नागेशीयं वाक्यं नागेशस्यदं वाक्यं। नागेशः दीक्षितस्य हृदये प्रवेशं कृत्वा दीक्षितं जानाति। सः कथयति दीक्षितस्यदमेव तात्पर्यं यदि ईप्सित पदं न दीयते तदा कर्तृद्देश्यं कर्म एतावदेव सूत्रं भवतु। यदि कर्तृद्देश्यं कर्म एतावदेव सूत्रं तदा दीक्षितेन किं प्रत्युदाहरणं दत्तं किं फलं दत्तं ईप्सितमं पदस्य तदा दत्तं पैसा ओदनं भुङ्क्ते। देवदत्तः पैसा ओदनं भुङ्क्ते। एतस्यापि तात्पर्यद्वयं।
पैसा ओदनम भुंक्ते इत्यस्यापि तात्पर्यद्वयम् एकं तात्पर्यम् इदानीं विस्फोरयति मूले एव सिद्धांत कौमुद्यां यदा कृत भोजनोपि कश्चित् कश्चित् कृत भोजनः कृतं भोजनं जेन असौ कृत भोजनः देवदत्तादि कृत यदा कृत भोजनः देवदत्तादिः पयो लाभेन पुनः ओदन भोजन प्रवर्तते तस्मिन् तदभिप्रायेण इदं प्रत्युदाहरणम् इति कश्चित् भोजनं कृतवान् अभिप्राय विस्फोरयामि कश्चन देवदत्तः वर्तते भोजनं कृतवान् तस्य बुभुक्षा शान्ता तदनन्तरं भोजनस्य इच्छैव नास्ति महत् भोजनं सा कृतवान् अत्यन्तं भोजनं कृतवान् विस्तृतम् अधिकं भोजनं कृतवान् बुभुक्षा नास्ति तथापि कश्चित् आगत्य कथयति यदि भवान् एतद् ओदनं भक्षयिष्यति तदा इदं पयः एकस्मिन् घटे सम्पूर्णेऽपि घटः पयः पूरितः घटः एकः स्वर्णकलशः यः कलशः पयसा पूरितः तर्हि पयः पूरित स्वर्णकलशः वर्तते तत्सर्वं स्वर्णकलशस्थं सर्वं पयः अहं तुभ्यं प्रदास्यामि यदि एतद् ओदनं त्वया भुज्यते यद्यपि सः भोजनं कृतवान् कृतभोजनः तथापि पुनः भोजने प्रवृत्तो भवति कथं पयः लाभेन यदि एतत् पयः स्वर्णकलशे यत् पयः वर्तते तस्य पयसः प्राप्तिः यथा स्यात् तदर्थं पुनः भोजने तावत् देवदत्तः प्रवृत्तो भवति तदा देवदत्त वृत्ति यः व्यापारः पयसा ओदनं भुङ्क्ते देवदत्तः इत्यत्र देवदत्तस्य उद्देश्यं किमस्ति यतोहि ईप्सित पदं नास्ति कर्तुरुद्देश्यं कर्म कर्ता कः देवदत्तः तस्य उद्देश्यं किं क्षुण्णवृत्तिः उद्देश्यं नास्ति मदीया क्षुण्णवृत्तिः स्यात् इति उद्देश्यं नास्ति अपि तु पयः लाभः पयः प्राप्तिरेव उद्देश्यम् अतः कर्तुः उद्देश्यं यत् पयः तस्य पयसः कर्मसंज्ञा भविष्यति यदि कर्मसंज्ञा तस्य भविष्यति तदा पयसा इति यत् कारणम् ओदनकर्मके भोजने पयसा इति साधनं कारणं वर्तते तस्य कारणस्य कर्मसंज्ञा भविष्यति ईप्सित तम पदाभावे यदि ईप्सित पदं न दीयते ईप्सित तममित्याकारकं पदं न दीयते कर्तुरुद्देश्यं कर्म इति सूत्रं क्रियते तदा कर्ता यः देवदत्तः तदीयं यदुद्देश्यं पयः प्राप्तिः अतः तादृशस्य उद्देश्यभूतस्य पयसः कर्मसंज्ञा भविष्यति अतः करणस्यापि कर्मसंज्ञा भविष्यति येन पयः ओदनो भुङ्क्ते पयः ओदनं भुङ्क्ते इति प्रयोगापत्तिः पयः ओदनं भुङ्क्ते इति प्रयोगापत्तिः अयं प्रयोगः असाधु कर्णत्व विवक्षया यदि पयसा इत्यस्य स्थाने कर्मसंज्ञा स्यात् तदा पयः ओदनं भुङ्क्ते इत्यसाधु किन्तु यदा मिश्रितं भोजनं करोति पयसा मिश्रितम् ओदनं भुङ्क्ते चेत् तदा पयो भुङ्क्ते ओदनं भुङ्क्ते इति वाक्यं साधु किन्तु यदा मिश्रितं नास्ति पयः पृथक् वर्तते तत्प्राप्त्यर्थं भुङ्क्ते तदा भुजिक्रियाय देवदत्तवृत्तिः उद्देश्यं वर्तते किं पयः प्राप्ति अतः तद् उद्देश्यभूतस्य पयसः कर्मसंज्ञायां संजातायां पयः ओदनं भुङ्क्ते इति कारक वाक्यस्य प्रयोगापत्तिः सप्रयोगः न स्यात् तदर्थं सूत्रे ईप्सित तमम् इत्याकारकं क्रियाप्रवृत्तिनिमित्तकं पदं देयम् यदि क्रियाप्रवृत्तिनिमित्तकं पदं दीयते उद्देश्यस्य इति पदं परित्यज्य तदा कर्तृवृत्तिव्यापारविशिष्टफलाश्रयत्वेन इच्छोद्देश्यस्य कर्मसंज्ञा अत्र कर्ता देवदत्तः तद्वृत्तिव्यापारः भोजनरूपव्यापारः गलविलादसंयोगानुकूलव्यापारः तादृशव्यापारप्रयोज्यं फलं गलविलादसंयोगः संयोगवत्पयः न तु संयोगवत् ओदनं संयोगवान् ओदनः न तु पयः अतः पयसः कर्मसंज्ञा न भविष्यति पुनः अहं कथयामि मध्ये किमपि अन्यदागतमासीत् कथयामि यत् यदा ईप्सिततमं पदं दीयते ईप्सिततममित्याकारकं पदं क्रियाप्रवृत्तिनिमित्तकम् एतावता देवदत्तः पयसा ओदनं भुङ्क्ते भुजिक्रियायाः कर्ता देवदत्तः तदवृत्तिव्यापारः गलविलादसंयोगानुकूलव्यापारः व्यापारविशिष्टं फलं गलविलादसंयोगः संयोगाश्रयत्वेन इच्छोद्देश्यता ओदनस्य वर्तते अतः ओदनस्यैव कर्मसंज्ञा भविष्यति अयमोदनः मदवृत्तिव्यापारजन्यफलवान् भवतु फलाश्रयत्वेन इच्छोद्देश्यस्य ओदनस्य कर्मसंज्ञा भविष्यति पयसः कर्मसंज्ञा न भविष्यति ईप्सिततमम् इत्याकारक पदप्रदानेन इति सिद्धांत कौमुद्यां मूले आगतमासीत् यस्य चर्चा शेखर ग्रंथे शेखरकारेण कृता इदानीं शेखरमहं पठामि भवन्तः शृण्वन्तु शेखरकारः कथयति
यदा कृतभोजनोपि देवदत्तः पयो लाभेन ओदन भोजने प्रवर्तते तदेदम उदाहरण प्रत्युदाहरणम तत्क्रियाया पैसा ओदनम भुंक्ते इति भुजिक्रियाया किम उद्देश्यम पया एव उद्देश्यम अतः उद्देश्य भूतस्य पैसा कर्म संज्ञा भविष्यति। ईप्सितम शब्दस्य क्रिया शब्दः मया पूर्वमेव उक्तम ईप्सितम शब्द प्रदानेन ईप्सितम शब्दः क्रिया प्रवृत्ति निमित्तकः आप धातुः शन प्रत्ययः आक्ता प्रत्ययः एतत् क्रिया प्रवृत्ति निमित्तकः अतः फलाश्रयत्वेन विवक्षितस्य कर्म संज्ञा फलाश्रयत्वेन विवक्षितः ओदनः वर्तते पयसः पयस्तु साधनम वर्तते करणम वर्तते न फलाश्रयत्वेन विवक्षितम यदि फलाश्रयत्वेन विवक्षितम तदा पयो भुंक्ते इति इष्टम एव वाक्यम अतः फलाश्रयत्वेन अविवक्षणात् न दोषः इति ईप्सितमं पदस्य तात्पर्यम्। मन्येहं कर्तुः किम इत्यस्य तात्पर्यं श्रीमद्भिः सम्यक्तया अधिगतम्। अवयवद्वारा समुदाय प्रश्नः अर्थात तमग्रहणं किं तमग्रहणं यत् इति बहुव्रीहिणा अवयवद्वारा समुदाय प्रश्नः ईप्सितमं ग्रहणं किं कर्तुद्देश्यं कर्म इत्येव सूत्रं येन पैसः कर्मत्वापत्तिः सा आपत्तिः न स्यात् तदर्थम् ईप्सित पदं देयम् इत्यादि सर्वमपि सम्यक्तया शेखरग्रन्थस्य ग्रन्थविभेदन पुरस्सरं यत् तात्पर्यं मया भवतां पुरतः उपस्थापितं तत् तात्पर्यं मन्येहं सर्वैः अवगतं सर्वैः अधिगृहीतं सर्वैः तावत् अधिगतं मन्येहं सर्वेपि तावत् सम्यक्तया ज्ञातवन्तः। अद्य अहम् अत्रैव उक्त्वा विरमामि। सर्वेपि धन्यवादार्हाः नमस्काराः सर्वेषां कृते वर्तन्ते भूयांसि नमांसि वर्तन्ते। अत्रैव अहं सर्वान् प्रणम्य विरमामि। धन्यवादाः नमस्काराः। ठीक चला है? इसमें बढ़िया चला है? इसमें रुकता नहीं। किसमें? जैसे भी कटाने हैं का यार।